प्राक्कक्षायाम् उद्भूतत्वं नाम किम् इति अस्माभिः दृष्टम्। अनुद्भूतत्वा भावकूटं नाम उद्भूतत्वम् इति। तत्र अभावानां समुदायः अभावकूटम्। तर्हि अभावः किं प्रतियोगिकः इति जिज्ञासायाम् अनुद्भूतत्वप्रतियोगिकः इति उक्तम्। तत्र अनुद्भूतत्वं नाम किम् इति ज्ञाते सत्येव अनुद्भूतत्वा अभावकूटं ज्ञातुं शक्यते इति कृत्वा अस्यां कक्षायां तावत् अनुद्भूतत्वं नाम किम् इति विचार्यते। तत्र अनुद्भूतत्वं तु जातिः इति स्वीक्रियते। किमर्थम् इति चेत् शुक्लत्वादिव्याप्यम् अनुद्भूतत्वं भिन्नं भिन्नं भवतु। यदि सर्वेषु रूपेषु एकमेव अनुद्भूतत्वं भवेत् तर्हि पूर्वप्रतिपादितरीत्या संकररूपदोषः प्रसज्येत। एवम् अत्र अनुद्भूतत्वम् इति स्वीक्रियताम्। शुक्लत्वं नास्ति, अनुद्भूतत्वं वर्तते। एवञ्च अन्यत्र क्वचित् अनुद्भूतत्वं नास्ति परन्तु शुक्लत्वं वर्तते। क्वचित् उभयोः संकरः, शुक्लत्वमपि वर्तते अनुद्भूतत्वमपि वर्तते इति एवं संकरः भवेत्। कदा? सर्वेषु विद्यमानम् अनुद्भूतत्वम् एकम् इति स्वीकृतं चेत्। यदि तावत् शुक्लत्वादिव्याप्यम् अनुद्भूतत्वं भिन्नं भिन्नम् इति स्वीक्रियते तर्हि यत्र एतत् अनुद्भूतत्वं शुक्लत्वाभावेन सह समानाधिकरणत्वेन दृष्टं तद् अनुद्भूतत्वं भिन्नम्। एवञ्च उभयोः समावेशः यत्र प्रतिपाद्यते तदनुद्भूतत्वं भिन्नमेव इति कृत्वा संकररूपदोषः प्रतिपादयितुं न शक्यते। अतः संकररूपदोष अभावात् जातित्वं तावत् अनुद्भूतत्वस्य सिद्ध्यति इति। एकत्वे अङ्गीक्रियमाणे पूर्ववत् संकरः भवेत्, इदन्तु उक्तमेव। अस्तु, इदानीम् अनुद्भूतत्वं भिन्नं भिन्नम् इति स्वीकृतं। कृष्णे विद्यमानम् अनुद्भूतत्वम् अन्यत्, शुक्ले विद्यमानम् अनुद्भूतत्वम् अन्यत्। अतः एव संकररूपदोषो नास्ति, जातित्वं स्वीक्रियते। तर्हि उद्भूतत्वस्थले यः श्रमः जातः सः अत्रापि भवेत्। उद्भूतत्वस्थले कः श्रमः जातः इति चेत् अनेके कार्यकारणभावाः कल्पनीयाः स्युः यदि उद्भूतत्वं भिन्नं भिन्नम् इति स्वीक्रियते चेदित्युक्तम्। तद्वत् अत्रापि स्यात् किल इति चेत् तदङ्गीक्रियते। अत्र तस्य अनेकत्वेपि न क्षतिः। यतोहि प्रत्यक्ष अभावं प्रति अनुद्भूतरूपं प्रयोजकम् अत्र द्रष्टुं प्रभवामः। द्रव्यचाक्षुष अभावं प्रति अनुद्भूतरूपं यद्वर्तते तत् प्रयोजकं भवति। तत्र प्रयोज्यप्रयोजकभावः किमर्थं निरूप्यते इति चेत् अभावः, अत्यन्ताभावः यः सः नित्यः, सः न उत्पद्यते चेत् अत्र कार्यता प्रतिपादयितुं न शक्यते द्रव्यचाक्षुषाभावे इति कृत्वा प्रयोज्यता इति वदामः। द्रव्यचाक्षुषाभावः अनुद्भूतरूपेण प्रयुज्यते इति। तस्मात् द्रव्यचाक्षुषाभावं प्रति अनुद्भूतरूपं प्रयोजकं भवति। तर्हि प्रयोजकतावच्छेदकं किम् इति जिज्ञासायाम् अनुद्भूतरूपं प्रयोजकं। तर्हि प्रयोजकतावच्छेदकम् अनुद्भूतत्वानि रूपत्वम् इत्येतत्। अनुद्भूतत्वं तावत् भिन्नं भिन्नम् इति कृत्वा नाना अनुद्भूतत्वानि अभाव द्रव्यचाक्षुषाभाव प्रयोजकतावच्छेदकानि भवन्ति। यदि अवच्छेदकं भिद्यते तर्हि सुतराम् अवच्छेद्यभूता प्रयोजकता अपि भिद्यते। एतत् ह्यः अस्माभिः दृष्टमासीत् प्राक्कक्षायाम्। अवच्छेदकभेदेन अवच्छेद्यस्यापि भेदः इति। तस्मात् प्रयोजकता अपि भिद्यते। प्रयोजकता यदि भिद्यते तर्हि प्रयोज्यप्रयोजकभावोऽपि भिद्यते। तर्हि कथं प्रयोज्यप्रयोजकभावः निरूपणीयः इति चेत् कृष्णद्रव्यचाक्षुषाभावं प्रति कृष्ण अनुद्भूतरूपं प्रयोजकम्, श्वेतगुणकद्रव्यचाक्षुष अभावं प्रति श्वेत अनुद्भूतरूपं प्रयोजकम्, अनन्तरं पीतद्रव्यचाक्षुषाभावं प्रति पीत अनुद्भूतरूपं प्रयोजकम् इत्येवं सप्त प्रयोज्यप्रयोजकभावाः निरूपणीयाः चेदपि श्रमः नास्ति। कार्यकारणभावे आधिक्यं भवति चेत् श्रमः, प्रयोज्यप्रयोजकभावाः अनेके भवन्ति चेदपि तत्र श्रमः नास्ति इति कृत्वा एतत् सर्वं स्वीक्रियते इति। प्रयोजकतावच्छेदकस्य अनुद्भूतत्वस्य भेदेन प्रयोजकतायाः अपि भेदः आवश्यकः।
चेत् प्रयोज्यप्रयोजकभावः तत्र प्रयोज्यप्रयोजकभावानां भेदः अनेकत्वं तावत् सिद्ध्यति चेदपि श्रमः नास्ति एतद् अङ्गीक्रियते अस्माभिः। एतावता अनुद्भूतत्वं नाम किम् इति अस्माभिर्दृष्टम्। अत्र शुक्लत्वादिव्याप्यं नाम शुक्ले विद्यमानम् अनुद्भूतत्वम् अन्यत् कृष्णे विद्यमानम् अनुद्भूतत्वम् अन्यत् जातिस्वरूपम् इति अस्माभिर्दृष्टम्। तादृश अनुद्भूतत्वं यद्वर्तते शुक्ले विद्यमानम् अनुद्भूतत्वं कृष्णे विद्यमानम् अनुद्भूतत्वम् इति यावन्ति अनुद्भूतत्वानि वर्तन्ते तेषां सर्वेषामपि अनुद्भूतत्वानाम् अभावः तेषां सर्वेषामपि अनुद्भूतत्वानाम् अभावः एव उद्भूतत्वम् इति। अभावानां समुदायः प्रत्येकम् अभावः अपेक्षते अनेक प्रतियोगिक एकः अभावः इति न प्रत्येकम् अभावः तादृश अभावाः ये वर्तन्ते तेषां स्फुटं नाम समुदायः एव उद्भूतत्वम् इति। उद्भूतत्वम् अपि किम् इति अस्माभिर्दृष्टम्। अयं विचारः क्व आरब्धः इति चेत् इन्द्रियलक्षणे तावत् शब्देतर उद्भूत विशेष गुण अनाश्रयत्वम् इत्यस्मिन् दले उद्भूत पदस्य किं सार्थक्यम् इत्यस्मिन् अंशे अयं विचारः प्रसक्तः आसीत्। तर्हि उद्भूतत्वम् इति गुणे विशेषणं नास्ति तर्हि चतुर्षु एतत् घ्राणादि चतुर्षु इन्द्रियेषु अव्याप्तिर्भवेदिति तदर्थम् अयं विचारः आरब्धः आसीत्। तत्रैव इदानीम् ईषत् पश्यामः उद्भूतत्वस्थले एव ईषत् पश्यामः। अत्र किमादाय उद्भूतत्वे संकरः प्रतिपादितः इति चेत् शुक्लत्वेन सह अत्र शुक्लत्वमादाय संकरः प्रदर्शितः सम्यक्। अत्र वयं द्रष्टुं प्रभवामः उद्भूतत्वं शुक्लत्वाभावः उद्भूतपीतरूपे अस्ति, शुक्लत्वम् उद्भूतत्वाभावः चक्षुरुगतरूपे वर्तते, एवञ्च उद्भूतश्वेते उद्भूतत्वमपि अस्ति शुक्लत्वमपि अस्ति। अतः अत्र संकररूपदोषः भवति इति पूर्वं निरूपितम्। इदानीं कः विचारः इति चेत् तर्हि उद्भूतत्वं न जातिः इति निर्वचनं कृतं, परन्तु शुक्लत्वेन सह संकरः प्रतिपादितः तर्हि शुक्लत्वमपि जातिर्न स्यात् तुल्ययुक्ते। यस्मात् उद्भूतत्वं न जातिः किमर्थं शुक्लत्वेन सह संकररूपदोषः अस्ति, तुल्ययुक्त्या शुक्लत्वमपि जातिर्नास्ति किमर्थम् उद्भूतत्वेन सह संकरः अस्ति इत्येतदर्थम्। तर्हि शुक्लरूपे विद्यमानं यत् शुक्लत्वं तज्जातिर्न स्यात् इति तत्र इदानीं विचारः क्रियते। यद्यपि शुक्लत्वस्य अपि उद्भूतत्वेन सह संकरात् जातित्वं न स्यात् उक्तरीत्या, तथापि गुणगतसंकरः न दोषाय इति न्यायेन शुक्लत्वस्य जातित्वे बाधकं न वर्तते। यथा अस्माभिः पूर्वं दृष्टं शरीरत्वस्य पृथिवीत्वेन सह संकरः अस्ति चेदपि शरीरत्वं न जातिः परन्तु पृथिवीत्वं जातिः इति स्वीकृतमासीत्। किमर्थम् इति चेत् पृथिवीत्वं गन्धसमवायिकारणतावच्छेदकं वर्तते। इदं यत् गन्धसमवायिकारणतावच्छेदकत्वम् इति एतत् उपोद्बलकं वर्तते उत्तेजकं वर्तते इति कृत्वा संकरः प्रतिबन्धकः न भवति इति दृष्टम्। तद्वदत्र वक्तुं न शक्यते। किमर्थं शुक्लत्वम् इति गुणगतधर्मः गुणानां समवायिकारणत्वमेव नाङ्गीक्रियते इति कृत्वा शुक्लत्वस्य समवायिकारणतावच्छेदकत्वम् इति वक्तुं यद्यपि न शक्यते, तथापि अन्यः न्यायः गुणगतसंकरः न दोषाय। नाम गुणगतपदार्थमादाय यदि संकरः प्रतिपाद्यते तर्हि तस्य पदार्थस्य कृते संकरः दोषरूपत्वेन न स्वीकार्यः इति। गुणगतसंकरः न दोषाय इति तेन न्यायेन इदानीं गुणगत नाम गुणसम्बन्धी गुणमादाय गुणगतधर्ममादाय यत्र संकरः प्रतिपाद्यते तत्र इदानीं शुक्लत्वम् इति गुणगतधर्मः तं धर्ममादाय उद्भूतत्वेन सह संकरः प्रतिपादितः चेत् सः संकरः तादृशगुणगतधर्मं प्रति प्रतिबन्धकः न भवति। जातित्वनिश्चये प्रतिबन्धकः न भवति, संकरः प्रतिबन्धको न भवति इति। तस्मात् शुक्लत्वं जातिः इत्यङ्गीकर्तुं शक्यते इत्यभिप्रायः। शुक्लत्वस्य जातित्वे बाधकं न वर्तते इति। तर्हि इदानीं पुनः अत्रैव विशेषतः विचारः कर्तुं युज्यते। किमिति उद्भूतत्वमिति यः पदार्थः सः अस्माभिः गुणेषु एव दृष्टः वर्तते। इदानीं रूपे उद्भूतत्वं, रसे उद्भूतत्वं, स्पर्शे, अनन्तरं शब्दे उद्भूतत्वम् इत्येवं गुणेषु उद्भूतत्वम् अस्माभिः एतावता विचारितमस्ति। तर्हि उद्भूतत्वम् इति यः धर्मः सोऽपि
गतः अस्ति, नाम गुणे विद्यमानः धर्मः, तादृश गुणे विद्यमान धर्मम् आदाय प्रतिपादितः अस्ति संकरः। तर्हि अयं यः संकरः सः गुणगत संकरः अस्ति। गुणगत संकरो नाम गुणे विद्यमान धर्मम् आदाय प्रापितः संकरः अस्ति। तर्हि अयं संकरः तत् प्रति नाम तादृश गुणे विद्यमानं धर्मं प्रति बाधकः न भवति संकरः। शुक्लत्वस्थले अस्माभिर्दृष्टम्। तर्हि उद्भूतत्वस्य कृतेपि संकरस्य जातित्वप्रतिबन्धकत्वं नास्ति। अतः उद्भूतत्वं जातिः इति स्वीक्रियते चेदपि श्रमः नास्ति इति। अतः अयं सर्वोऽपि विचारः अस्मिन् पक्षे अनपेक्षितः भवति। सर्वोऽपि विचारो नाम उद्भूतत्वं शुक्लत्वेन तत्र संकरितं वर्तते, अतः तस्य जातित्वं न सिद्ध्यति, अतः निर्वचनं कर्तव्यं। निर्वचनं क्रियते चेत् तत्र मध्ये एतद् अयं विषयोऽपि आगतः। शुक्लत्वादि व्याप्यम् उद्भूतत्वं भिन्नं भिन्नं भवतु इति अवान्तरशङ्का। तत् अङ्गीकर्तुं न शक्यते। तथा अङ्गीक्रियमाणे द्रव्यचाक्षुषं प्रति उद्भूतरूपं कारणमित्यस्मिन् स्थले कारणतावच्छेदकीभूतम् उद्भूतत्वं भिद्यते। तत् अवच्छेदकभेदेन अवच्छेद्यस्यापि भेदः नाम कारणकार्यापि भेदस्य, तथा सति अनेके कार्यकारणभावाः स्युः। अतः उद्भूतत्वं भिन्नं भिन्नम् इति स्वीकर्तुं न शक्यते। एकमेव उद्भूतत्वं स्वीकार्यम्। एकमेव उद्भूतत्वं यदि स्वीक्रियते गुणेषु तर्हि संकररूपदोषः स्थिरः। अतः जातित्वं न सिद्ध्यति इति कृत्वा निर्वचनं कर्तव्यम्। अनुद्भूतत्वाभावकूटं। तर्हि अनुद्भूतत्वं नाम किम् इति अनुद्भूतत्वस्थलेपि तत्र विशेषतः अस्माभिः अंशः दृष्टः। अनुद्भूतत्वं तु भिन्नं भिन्नं, तच्च अनुद्भूतत्वं जातिरुस्वरूपमपि इति स्वीक्रियते। भिन्नं भिन्नं चेत् प्रयोज्यप्रयोजकभावः भिद्यन्ते चेदिष्टापत्तिः इति। एतावान् यः कोटिक्रमः, एतावान् यः विचारः, सः सर्वोऽपि अस्मिन् पक्षे व्यर्थः एव। किमर्थम्? उद्भूतत्वं जातिः एव। गुणेषु विद्यमानः उद्भूतत्वमिति धर्मः, तदादाय तं धर्ममादाय प्रतिपादितः अस्ति संकरः। तर्हि अयं संकरः गुणगतधर्मं प्रति जातित्वनिश्चये बाधकः न भवति। अतः उद्भूतत्वं जातिः इत्यपि स्वीकर्तुं शक्यते इति एकः पक्षः। द्वितीयः पक्षः वर्तते उद्भूतत्वं केवल गुणेषु नास्ति। उद्भूतत्वं नाम किम्? आहत्य उद्भूतत्वस्य स्वरूपं किम् इति चेत् प्रत्यक्षं यद्वशात् प्रत्यक्षं जायते, प्रत्यक्षयोग्यत्वम् इत्यभिप्रायः। प्रत्यक्षत्वप्रयोजको धर्मः इत्यपि वदन्ति। तादृश प्रत्यक्षयोग्यत्वं तत् यथा गुणेषु वर्तते तद्वत् घटादि द्रव्येषु वर्तते, गमनादि क्रियास्वपि वर्तते। तर्हि उद्भूतत्वमिति केवल गुणेष्वेव वर्तते इति निर्बन्धो नास्ति। द्रव्येष्वपि अस्ति, गुणेष्वपि वर्तते, क्रियास्वपि वर्तते। अतः गुणगतसंकरः इति न्यायस्य स्वरूपम् ईषत् चिन्तनीयं भवति अस्मिन् स्तरे। किमिति? गुणगतसंकरः नाम गुणगतः एव यः धर्मः, गुणे एव विद्यमानः यः धर्मः, तं धर्मम् आदाय प्रतिपादितः यः संकरः, तादृशसंकरः तं धर्मं प्रति जातित्वनिश्चये बाधकः न भवति इत्यभिप्रायः। तर्हि प्रकृतस्थले उद्भूतत्वमिति केवल गुणे विद्यमानः धर्मः वा इति चेन्न। उद्भूतत्वं घटेप्यस्ति, क्रियास्वपि वर्तते। तर्हि गुणगतसंकरः दोषाय इति नियमः अत्र न भवति। किमर्थं? गुणे एव विद्यमानः यः धर्मः तं धर्ममादाय प्रापितः यः संकरः, तथा अत्र स्थितिर्नास्ति। उद्भूतत्वमादाय यद्यपि संकरः प्रापितः प्रतिपादितः, तथापि उद्भूतत्वमिति केवलगुणगतः धर्मो नास्ति। अतः केवलगुणगतत्वाभावात् अयं संकरः उद्भूतत्वस्य कृते जातित्वप्रतिबन्धकः भवेदेव। जातित्व प्रतिबन्धकः भवेदेव, शुक्लत्वस्य कृते प्रतिबन्धकः न भवति। एकः एव संकरः एकं धर्मं प्रति जातित्वनिश्चये बाधकः अस्ति, अपरं धर्मं प्रति बाधकः नास्ति। किमर्थं? शुक्लत्वमिति यः धर्मः सः गुणेष्वेव वर्तते। उद्भूतत्वमिति यः धर्मः सः गुणेष्वपि अस्ति, द्रव्येष्वपि वर्तते इति कृत्वा एतस्य कृते, उद्भूतत्वस्य कृते अयम् एव संकरः बाधकः अस्ति, शुक्लत्वस्य कृते बाधकः नास्ति इति द्वितीयः पक्षः। अस्मिन् पक्षे तावत् जातित्वे बाधकं वर्तते इति कृत्वा निर्वचनम् आवश्यकम् इत्येतदर्थं पूर्वं
सर्वोऽपि विचारः यः कृतः सः सार्थकः इति द्वितीयः पक्षः। कैश्चित् उद्भूतत्वस्य घटादिद्रव्येष्वपि सत्त्वात् केवलगुणगतत्वाभावेन संकरस्य बाधकत्वात् न जातित्वम् इति निर्वचनम् आवश्यकम् इति उच्यते, कैश्चित् उच्यते, एवं निरूप्यते इति द्वितीयः पक्षः। सम्यक्। तदुत्तरकाले विशेषपदस्य सार्थक्यं पश्यामः। उद्भूतत्वम् इति यद् विशेषणं गुणे विशेषणं तस्य सार्थक्यं दृष्टं, तत्र महान् विचारः कृतः। इदानीम् अग्रिमः पदार्थः अस्ति विशेष इति। विशेषमिति शब्दः शब्देतर उद्भूत विशेषगुण अनाश्रयत्वम् इत्यत्र यदि विशेष इति पदं नास्ति तर्हि किं भवेत् इति विचारः। तर्हि लक्षणं कथं भवेत्? शब्देतर उद्भूतगुण अनाश्रयत्वे सति इति। अत्र विशेषपदं निष्कासितं। तर्हि उद्भूतगुण अनाश्रयत्वे सति ज्ञानकारणमनस्संयोगाश्रयत्वम् इत्येव लक्षणं भवेत्। एवं तथा सति सर्वत्र इन्द्रियेषु शब्देतर उद्भूत सामान्यगुणः यः संयोगः तदाश्रयत्वमेव वर्तते इति असम्भवरूपदोषः। अत्र पूर्वं वयं द्रष्टुं प्रभवामः। सर्वेषु इन्द्रियेषु रूपरसादि अनुद्भूताः गुणाः वर्तन्ते। एवं अनुद्भूताः विशेषगुणाः वर्तन्ते। तथापि संयोगः यः उद्भूतः यः संयोगः तादृशसंयोगोऽपि एतेषु षट्सु अपि इन्द्रियेषु वर्तते। एतानि षडपि इन्द्रियाणि एतद्रूपाणि किं मूर्तरूपाणि वर्तन्ते। तर्हि एतेषां नियमेन विभुना सह संयोगः वर्तते एव। विभुना सह संयोगः मूर्तत्वादेव एतेषां सर्वदा वर्तते। स च संयोगः उद्भूतः इति स्वीक्रियते चेदपि श्रमः नास्ति। अतः तादृशः यः उद्भूतसंयोगः एतेषु षट्सु अपि इन्द्रियेषु वर्तते। शब्द अतिरिक्तः यः उद्भूतगुणः, कः गुणः? उद्भूतसंयोगः। तद् आश्रयत्वमेव एतेषु षट्सु वर्तते, अनाश्रयत्वं नास्ति इति कृत्वा अत्र दोषः तावत् भवति असम्भवरूपदोषः। क्वचिदपि समन्वयः न भवति इति कृत्वा असम्भवरूपदोषः अत्र भवति इति। एवं तदाश्रयत्वम् एव वर्तते सर्वेषु इन्द्रियेषु, अनाश्रयत्वम् अपेक्षितमासीत् तन्नास्ति इति कृत्वा असम्भवः। अतः गुणे विशेषत्वम् इति विशेषणं दीयते। एवं गुणे विशेषत्वम् इति विशेषणं दीयते। तथा सति यमादाय यं गुणम् आदाय उद्भूतगुणमादाय तदाश्रयत्वमादाय असम्भवः प्रतिपादितः सः अत्र वारयितुं शक्यते। किमर्थं? सः यः गुणः संयोगः सः सामान्यगुणः वर्तते। सामान्यगुणः नाम कः अभिप्रायः? सर्वेषु द्रव्येषु अस्ति संयोगः। संयोगः इति यः गुणः सः सर्वेषु द्रव्येषु वर्तते। तस्मात् संयोगः सामान्यगुणः अस्ति, न तु विशेषगुणः। अतः तं सामान्यगुणमादाय युष्माभिः अत्र विचारः कर्तुं न शक्यते। किमर्थम्? अस्माभिः गुणे विशेषत्वम् इति विशेषणं दत्तं, संयोगे तु तन्नास्ति इत्यभिप्रायः। अतः सर्वत्र इन्द्रिये शब्देतर उद्भूत विशेषगुणः न कोऽप्यस्ति इति कृत्वा असम्भवः नास्ति। अत्र न अव्याप्तिरिति लिखितं, न असम्भवः इत्यपेक्षते। सम्यक्। एतावता विशेषपदस्य अस्माभिः सार्थक्यं दृष्टम्। अत्रैव विशेषतः विचारः एवं वर्तते। किमिति चेत् अवान्तरशङ्का एवं भवेत्। इदानीम् उद्भूतः यः गुणः, शब्द अतिरिक्तः यः उद्भूतगुणः तदाश्रयत्वमिति, तर्हि संयोगः उद्भूतः इति स्वीकृत्य अस्माभिः अत्र विचारः कृतः। यदि संयोगः उद्भूतः तर्हि तस्य प्रत्यक्षं किमर्थं न जायते? इन्द्रियसंयोगस्य प्रत्यक्षं किमर्थं न जायते इति चेत् तत्र उत्तरं सुलभमस्ति। संयोगस्य प्रत्यक्षार्थम् अवयवस्य प्रत्यक्षम् अपेक्षते, तदभावे सति संयोगः प्रत्यक्षीकर्तुं न शक्यते इति एतत् सुलभमस्ति। अस्तु, तर्हि इतरे ये गुणाः वर्तन्ते, एकत्वं वा इत्यादिकं, तत् किमर्थं प्रत्यक्षीकर्तुं न शक्यते? तेऽपि उद्भूताः, ते गुणापि यदि उद्भूताः भवन्ति तेषां प्रत्यक्षं किमर्थं न जायते इति प्रश्नः स्यात्। तत्र अग्रे प्रौढग्रन्थेषु एवं निरूप्यते। सन्निकर्षघटिकीभूतः यः संयोगः, प्रत्यक्षस्थले सन्निकर्षः यः कारणत्वेन स्वीक्रियते, तादृशसन्निकर्षघटकीभूतः यः संयोगः तत् संयोगसामानाधिकरण्येन उद्भूतरूपम् अपेक्षते इति। चाक्षुषं प्रति
तादृश सन्निकर्ष घटकीभूत संयोग सामानाधिकरणेन उद्भूत रूपमपेक्षते त्वाचं प्रति सन्निकर्ष घटकीभूत संयोग सामानाधिकरणेन उद्भूत स्पर्शः अपेक्षते। प्रकृतस्थले तावत् इन्द्रियादिगतानां सामान्यगुणानाम् उद्भूतत्वेपि तत्र चक्षुसन्निकर्ष घटकीभूत संयोग सामानाधिकरणेन उद्भूत रूपं वा उद्भूत स्पर्शो वा नास्ति इति कृत्वा सामान्यगुणानां इन्द्रियादिगतानाम् उद्भूत सामान्यगुणानाम् उद्भूतत्वेपि प्रत्यक्षं न जायते। संयोगस्थले सुलभतया वारयितुं शक्यते, तथापि इतरे ये गुणाः एकत्वादिगुणाः तेषां कृते कथं वारणम् इति चेत् तत्र एतादृश सन्निकर्ष घटकीभूत संयोग सामानाधिकरणेन उद्भूत रूपं नास्ति, उद्भूत स्पर्शः नास्ति इति कृत्वा एतेषां सामान्यगुणानां तत्र उद्भूतत्वेपि प्रत्यक्षं न जायते इति वर्णनं सम्भवति। एतावता विशेषपदस्य सार्थक्यम् अस्माभिर्दृष्टम्। अग्रिमकक्षायां द्वितीयदले मनस्संयोगे ज्ञानकारणत्वम् इति विशेषणं तस्य सार्थक्यं पश्यामः।